एताज्योतसदिग्भ्यस्तु सर्वतः पदशङ्करः। इति श्री अस्य श्री प्राणप्रतिष्ठमहामन्त्रस्य ब्रह्म विष्णु महेश्वर ऋषिः प्राणाशक्तिः ह्रां बीजं ह्रीं शक्तिः क्रों कीलकं मम आत्मप्रसादसिद्ध्यर्थे श्री ओंकारेश्वर स्वामी देवता प्राणप्रतिष्ठजपे विनियोगः। राम अङ्गुष्ठाभ्य नमः, ह्रीं तर्जनीभ्य नमः, ह्रूं मध्यमाभ्य नमः, ह्रैं अनामिकाभ्य नमः, ह्रौं कनिष्ठिकाभ्य नमः, रां करतलकृष्टाभ्य नमः, रां हृदयाय नमः, ह्रीं शिरसे स्वाहा, ह्रौं शिखाय षडो, ह्रैं कवचाय हुं, ह्रौं नेत्रत्रयाय षडो, रहः स्त्रायपडो भूर्भुवस्वरोमिति दिग्बन्धः। ध्यानम्। ॐ नमः शिवाभ्यां नवयवनाभ्यां परस्पराश्लिष्टा मुपुर्धराभ्यां नगेन्द्रकन्या वृषकेतनाभ्यां नमो नमः शङ्करपार्वतीभ्याम्। ॐ वन्दे शम्भुमापदिं त्रिजगद्गुरुं वन्दे जगत्कारणं वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनां पतिम्। ॐ शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णोर्विष्णोश्च हृदयगुं शिवः। ॐ सज्जो जातं प्रपद्यामि सज्जो जाताय वै नमो नमः। भवे भवे नाति भवे भवस्मां भवे भवे नाति भवे भवस्मां भवोद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमद।